नमो नमः आत्मीयः छात्राः, अद्य दिने वयं पश्यामः मम प्रिय पुस्तकं अभिज्ञान शाकुंतलम। पहा बाळांनो, 10वीच्या बोर्डाच्या प्रश्नपत्रिकेमध्ये संस्कृत विषयामध्ये आपल्याला 5 गुणांचा निबंध लिहायचा असतो आणि त्यामध्ये मम प्रिय पुस्तकम हा विषय आहे। तर त्याच्यावरती अभिज्ञान शाकुंतलम हे मी पुस्तक वाचलं होतं आणि त्याविषयी तुम्हाला हा पाठवून दिलेला निबंध पहा। मम प्रिय पुस्तकम अभिज्ञान शाकुंतलम अस्ति। इदं संस्कृत साहित्यस्य सर्वश्रेष्ठ नाटकं मन्यन्ते। पुस्तकानि एव अस्माकं सम्मित्राणि सन्ति। तानि न केवलम् अस्माकं मनोरञ्जनं न कुर्वन्ति, अपि तु अस्माकं ज्ञानवर्धनम् अपि कुर्वन्ति। मया अनेकानि पुस्तकानि पठितानि, किन्तु मम अतीव प्रिय पुस्तकं तु अभिज्ञानशाकुन्तलम् एव अस्ति। एतत् नाटकं महाकविना कालिदासेन रचितम् इति सर्वविदितमेव एव च। इदं विश्वप्रसिद्धं संस्कृतनाटकम् अस्ति। कालिदासस्य अन्याः रचनाः अपि अमरा, किन्तु इयं रचना देशकालातीताम् अस्ति। विदेशे अपि इदं नाटकं सुविख्यातम् अस्ति। अत्र दुष्यन्तशकुन्तलयोः प्रेमकथां वर्णिता। तस्य भाषा सरला सरसा अलङ्कृतां च अस्ति। अस्य नाटकस्य प्रसादगुणेन बालाः वृद्धाः युवकाः अपि सर्वे तदं नाटकं पठन्ति। काव्येषु नाटकं रम्यं तथा तत्र रमया शाकुन्तलम् इति आन्तरिक अत्र सर्वथां सार्थकां भवति। काव्यसुन्दरतां भावसम्पदाम् अद्भुतं वर्णनं च मां नितरं मोहयन्ति। जर्मन् भाषामपि अस्य अनुवादः अभवत्। अस्मिन् नाटके राजा दुष्यन्तस्य शाकुन्तलायाः च प्रेमकथाः, विवाहः, वियोगः, पुनर्मिलनं च अपि वर्णितं। तथा महाभारतं गृहीतम् अस्ति। अत्र पुस्तकं संस्कृतभाषा अति सरला सरसा रसमयी च अस्ति। अस्य पुस्तकस्य उत्कृष्टतां सूचयति। इयं रचना न केवलं भारतीयसंस्कृते अपि तु विश्वं सर्वोत्तमं रचनाम् एव। येन एतत् नाटकं न पठितं तेन अवश्यमेव पठितव्यम्। अतः एतत् पुस्तकं मम बहु प्रियः अस्ति। धन्यवाद। पहा बाळांनो, 5 गुणांसाठी आपल्याला एवढा निबंध लिहायचा आहे। त्याचा नमुना मी तुम्हाला इथं पाठवलेला आहे, तो नीट लिहून घेऊन पाठ करायचा आहे। धन्यवाद।